हरिः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यामस्तिनादप्रबोधिनीं श्रियं देवीमुपवह्ये श्रीमां देवी जुषतां कांसोऽस्मितां हिरण्यं प्राकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपव्वये श्रियम् चन्द्रां प्रभासां यशसां ज्वलन्तीं श्रियं लोके देवजुष्टाम् उदारां तां पद्मिनीं हीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिः तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवः सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽसुराष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासां मलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमः समृद्धिं च सर्वाणि नुदु मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपव्वये श्रियम् मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनां रोपमन्यश्च मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूतां मयि सम्भव कर्दमम् श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजनन्तु सिग्धानि चिक्लीतवस मे गृहे निच देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीम् चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं प्रभूतं गावोद्वाशोऽश्वानं विन्देयं पुरुषानहम् यस्रुचिस्प्रयतो भूत्वा जुहुयादाजवन्महम् श्रियं पञ्चदशश्चञ्च श्रीकामः सततं जपेत्।